श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृते। मानातीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षपीठिं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिम प्राप्तिनीनां प्रजानां श्रेयो मूर्ति श्रियम् अशरणः त्वां चरण्यां प्रबध्ये। मानातीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षपीठिं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां श्रेयो मूर्ति श्रियम् अशरणः त्वां शरण्यां प्रबध्ये। आविर्भावकलशजलधौ अध्वरे वापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैः अनवधिगुणा स्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवति देहिभिस्तूयमाना तामेव त्वाम् अनितरगतिः स्तोतुमाशं समानः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां जन्मस्तेमप्रलयरचना जङ्गमा जङ्गमानां तत्कल्याणं किमपि यमिना एकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्गं निष्प्रद्योहप्रणयघटितं देवि नित्यानपायम्। विष्णुस्त्वं चे अनवधिगुणं द्वन्द्वम् अन्योन्यलक्ष्यं शेषचित्तं विमलमनसां मौलयश्च श्रुतीनां सम्बध्यन्ते विहरणविधौ यस्य शय्या विशेषाः उद्देश्यत्वं जननि भजदोरुज्झितोपाधिघन्तं प्रत्यक्रूवे हविषीवयो एकहेषित्वयोगात् पद्मे पत्युत्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन् मानसं नः। पश्यन्तेषु श्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्य त्रिकोणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या ददति इवयोरक्षसारप्रचारम्। अस्येषाना त्वमसि जगत संश्रयन्ति मुकुन्दं लक्ष्मीपद्मा जलति तनया विष्णुपत्नी इन्दिरेति। यन्नामानि श्रुतिपरिपनान् एवमावर्तयन्तो नावर्तन्ते धुरितपवन प्रेरिते जन्मचक्रे। त्वामेवाहुः कदिचिदपरे त्वत्प्रियं लोकनाथं किं थैरन्तःकलहमलिनैर्किञ्चिदुद्धीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचकृत्स्त्वां प्रियसहचरीम् ऐकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राप्तुम् अन्वीयसे त्वं धूरोक्षिप्तैरिव मधुरथा दुग्धराशेः तरङ्गैः दद्दे शोभां हरिमरकते तावकी मूर्तिराध्या तन्वे तुङ्गस्थनभरणथा तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलयै नित्यमानन्दसिन्धौ
इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतखैर्येकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैत्वदीतैः अग्रे भर्तु सरसिजमये भद्रपीठे निषण्णाम् अम्बोरासेः अधिकदसुधा सम्प्लवाम् उत्थितां त्वां पुष्पासारस्तकितभुवनैः पुष्कलावर्तघात्यैः क्लुप्तारम्भाः कनककलशैरप्यषिञ्चन् गजेन्द्राः आलोक्य त्वाम् अमृतसकचे विष्णुवक्षस्थलस्थां शापाक्रान्ता क्षरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूय त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्तान भृतुभिः अमृतासार नीलां भुवावैः अम्बोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यामहमहमिकां तन्वदे सम्पदोघाः योगारम्भत्वरितमनसो युष्मतैकान्तयुक्तं धर्मं प्राप्तुं प्रथममिकये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहाद् अम्बराद् अम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमां नायवाचां चूडापीठं तव पतयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरस चामर स्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विनः सञ्चरन्ति ऊरे कर्तुं कुशलमखिलं जेतुमाधीनरातीन् धूरे कर्तुं दुरितनिवहं त्यक्तुमाद्याम् अविद्याम् अम्बस्तम्भाद् अधिकजनन ग्रामसीमान्तरेखाम् आलम्भन्ते विमलमनसो विष्णुकान्ते दयां ते जादाकाङ्क्षा जननि इवयो एकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं सेवे देवि ददृशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नेषन्नमिदशिरसो यापयित्वा शरीरं वर्तिष्यन्ते विदमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितधयै सान्त्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसंब्रह्मचर्यैः धर्मे तापत्रयविरचिते घाटतप्तं क्षणं माम् आगिञ्जन्यक्लपितमनघैरार्तयेताः कटाक्षैः सम्बध्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमियतः शीतलो धारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातस्सोऽहं जननि युवयोरेकलक्ष्यं दयायाः
दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदनिगमवचसां मौलिमन्दारमाला सम्बद्धिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदनिगमवचसां मौलिमन्दारमाला सम्बद्धिव्या मधुविजयन सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उभचटगुरुभक्तेः उत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति उभचितगुरुभक्तेः उत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति कवितार्किकसंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीस्तुतेः।